वरुणेन्द्ररुद्रमरुत स्तन्वन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुरासुरगणा देवाय तस्मै नमः। श्रीमच्चन्दनचर्चितोज्ज्वलवपु शुक्लाम्बरा मल्लिका मालालङ्कृतकुण्डला प्रविलसन् मुक्तावलीशोभिता सर्वज्ञाननिदानपुस्तकधरा रुद्राक्षमालाधरा वाग्देवी वदनाम्बुजे वसतु मे त्रैलोक्यमाता चिरम्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। नमो भगवते तस्मै व्यासाय मिततेजसे यस्य प्रसादात् वक्ष्यामि नारायणकथामिमाम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुत स्तन्वन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुरासुरगणा देवाय तस्मै नमः। श्रीमच्चन्दनचर्चितोज्ज्वलवपु शुक्लाम्बरा मल्लिका मालालङ्कृतकुण्डला प्रविलसन् मुक्तावलीशोभिता सर्वज्ञाननिदानपुस्तकधरा रुद्राक्षमालाधरा वाग्देवी वदनाम्बुजे वसतु मे त्रैलोक्यमाता चिरम्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। नमो भगवते तस्मै व्यासाय मिततेजसे यस्य प्रसादात् वक्ष्यामि नारायणकथामिमाम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। भवानी स्तोतुं त्वां प्रभवति चतुर्भेण वदने प्रजानामीशानः त्रिपुरमथनः पञ्चभिरपि षड्भिः सेनानिः दशशतमुखैरप्यहिपतिः तदान्येषां केषां कथय कथमस्मिन्नवसरः ऋतक्षीरद्राक्षा मधुमधुरिमा
विषयः तथा ते सौन्दर्यं परमशिवदृङ्मात्रविषयः कथं कारं ब्रूमः सकलनिगमा गोचरगुणी मुखे ते ताम्बूलं नयनयुगले कज्जलकला ललाटे काश्मीरं विलसति गले मौक्तिकलता स्फुरत् काञ्चीशाटी पृथुकटितटे हाटकमयी भजामि त्वां गौरी नगपति किशोरीमविरतम् विराजन्मन्दार द्रुमकुसुमहारस्तनतटी नदद्वीणानाद श्रवणविलसत् कुण्डलगुणा लताङ्गी मातङ्गी रुचिरगतिभङ्गी भगवती सती शम्भोरम्भो रुहचटुलचक्षुर्विजयते नवीनार्क भ्राजन् मणिकनक भूषा परिकरे वृताङ्गे सारङ्गे रुचिरनयनाङ्गे कृतशिवा तटे पीताम्बरललितमञ्जीरसुभगा ममापर्णा पूर्णा निरवधि सुखैरस्तु सुमुखी हिमाद्रेः सम्भूता सुललितकरैः पल्लवयुता सुपुष्पा मुक्ताभिः भ्रमरकलिता चालकभरैः कृतस्थाणुस्थाना कुचफलनता सूक्तिसरसा रुजांहन्त्री गन्त्री विलसति चिदानन्दलतिका कतिपयगुणैः सादरमिह श्रयन्त्यन्ये वल्ली मम तु मतिरेवं विलसति अपर्णैका सेव्या जगति सकलैर्यत् परिवृतः पुराणोऽपि स्थाणुर्फलति किल कैवल्यपदवी विधात्री धर्माणां त्वमसि सकलां नाय जननी त्वमर्थानां मूलं धनधनमनीयाङ्घ्रिकमले त्वमादिः कामानां जननी कृतकन्दर्पविजये सतां मुक्तेर्बीजं त्वमसि परमवैराग्यप्रदे
सुता भक्तिस्ते यदपि न ममालोलमनसः त्वया तु श्रीमत्या सदयमवलोक्योऽहमधुना पयोदः पानीयं दिशति मधुरं चातकमुखे वृषंशङ्के कैर्वा विधिभिरनुनीता मम मतिः कृपापाङ्गालोकं वितरतरसा साधुचरिते न ते युक्तोपेक्षा मयि शरणदीक्षामुपगते न चेदेष्टं दद्यात् अनुपदमहो कल्पलतिका विशेषः सामान्यः कथमितरवल्ली परिकरे महान्तं विश्वासं तव चरणपङ्केरुहयुगे निधायान्यन्नेवा श्रितमिह मया दैवतमुमे तथापि त्वच्चेतो यदि मयि न जायेत सदयम् निरालम्बोलम्बोदरजननिकं यामि शरणम् अयस्पर्शे लग्नं सपदि लभते हेमपदवी यथारथ्यापाथः शुचि भवति गङ्गौघमिलितम् तथा तत्तत्पापैः अतिमलिनमन्तर्मम यदि त्वयि प्रेम्णा सक्तं कथमिव न जायेत विमलम् त्वदन्यस्मादिच्छा विषयफललाभेन नियमः त्वमज्ञानामीच्छा धिकमपि समर्था वितरणे इति प्राहु प्राञ्चः कमलभवनाद्यास्त्वयि मनः त्वदासक्तं नक्तं दिवमुचितमीशानि कुरुत स्फुरन्नानारत्न स्फटिकमयभित्तिप्रतिफलत् त्वदाकारं चञ्चच्छधरकला सौधशिखरम् मुकुन्द ब्रह्मेन्द्र प्रभृतिपरिवारं विजयते तवागारं रम्यं त्रिभुवनमहाराजगृहिणी निवासः कैलासे विधिशतमखाद्याः स्तुतिकराः कुटुम्बं त्रैलोक्यं कृतकरपुटः सेधिनिकरः महेशः प्राणेशः तदवनिधराधीशतनये
शमशनमाशानिवसनम् श्मशानं क्रीडाभुः भुजगनिवहो भूषणविधिः समग्रा सामग्री जगति विदितैव स्मररिपुः यदेतस्यैश्वर्यं तव जननि सौभाग्यमहिमा अशेष ब्रह्माण्ड प्रलय विधिनैसर्गिकमतिः श्मशानेष्वासीनः कृतभसितलेपः पशुपतिः दधौ कण्ठे हालाहलमखिलभूगोलकृपया भवत्याः सङ्गत्याः फलमिति च कल्याणि कलये त्वदीयं सौन्दर्यं निरतिशयमालोक्य परया भियैवासीत् गङ्गा जलमयतनुः शैलतनये तदेतस्यास्तस्मात् वदनकमलं वीक्ष्य कृपया प्रतिष्ठामातन्वन् निजशिरसि वासेन गिरिशः विशाल श्रीखण्ड द्रवमृगमदाकीर्णघुसृण प्रसूनव्यामिश्रं भगवति तवाभ्यङ्गसलिलम् समादाय स्रष्टा चलितपदपांसुन्निजकरहे समाधत्ते सृष्टि विबुधपुरपङ्केरुहदृशाम् वसन्ते सानन्दे कुसुमितलताभिः